अधोदत्तं गद्यखण्डं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। નીચે આપેલો ગદ્યખંડ વાંચી પ્રશ્નોના ઉત્તર સંસ્કૃત ભાષામાં લખો. પૂરા ભારતવર્ષે કપિલવસ્તુ નામની નગરે શુદ્ધોદનો નામ નરપતિः આસીत्. માયાદેવી તસ્ય ભાર્યા આસીत्. તયોः એવ આત્મજસ્ય સિદ્ધાર્થ ઇતિ અભિધાનમાસીत्. असौ राजपुत्रः गुणवान् रूपवान् बलवान् आसीत्. तस्य जन्मनः सप्तमे दिने तस्य माता दिवङ्गता. ततः प्रभृति शुद्धोदनः सिद्धार्थं महता स्नेहेन अपोषयत्. बाल्यकाले शीघ्रमेव स सर्वासु विद्यासु कलासु च कुशलोऽभवत्. ગદ્યખંડના આધારે પ્રશ્નો સંસ્કૃતમાં અને સંસ્કૃત ભાષામાં એમના જવાબ. પ્રશ્નો જોઈએ. પહેલો પ્રશ્ન, પૂરા ભારતવર્ષે કસ્મિન નગરે શુદ્ધોદનઃ નામ નરપતિઃ આસીत्. તો એના ઉત્તરમાં જોઈએ તો પૂરા ભારતવર્ષે કપિલવસ્તુ નામની નગરે શુદ્ધોદનઃ નામ નરપતિઃ આસીत्. ત્યારબાદ બીજા પ્રશ્નમાં જોઈએ તો શુદ્ધોદનસ્ય ભાર્યા કા આસીत्. તો શુદ્ધોદનસ્ય ભાર્યા માયાદેવી આસીत्. ત્રીજા પ્રશ્નમાં નૃપસ્ય આત્મજસ્ય કિમ અભિધાનમાસીत्. તો એના ઉત્તરમાં નૃપસ્ય આત્મજસ્ય સિદ્ધાર્થ ઇતિ અભિધાનમ આસીत्. ચોથા પ્રશ્નમાં રાજપુત્રઃ કીદૃશઃ આસીत्. રાજપુત્રઃ ગુણવાન રૂપવાન બલવાન ચ આસીत्. બીજો ગદ્યખંડ, મયુરોતીવ સુંદરો વિહગઃ તસ્ય પુચ્છં મનોહરમ. वर्षासु यदा धनानां गर्जनं श्रूयते तदा मयूरः हर्षेण नृत्यति. वृक्षस्य शाखायां स्थितः स मधुराभिः केकाभिरस्मानालादयति. तस्य रमणीयं रूपं दृष्ट्वा मनोहराश्च केकाः श्रुत्वा बालाः मोदन्ते. मयूरस्य स्वरो मधुरः, काकस्य तु परुषः. मयूरः सरस्वत्याः वाहनमिति जनाः वदन्ति. પહેલો પ્રશ્ન, મયુરઃ કીદૃશઃ વિહગઃ. તો કે મયુરઃ અતીવ સુંદરો વિહગઃ. મયુરસ્ય પુચ્છં કીદૃશં. મયુરસ્ય પુચ્છં મનોહરમ. કદા મયુરઃ હર્ષેણ નૃત્યતિ. વર્ષાસુ યદા ઘનાનાં ગર્જनं શ્રૂયતે તદા મયુરઃ હર્ષેણ નૃત્યતિ. કસ્ય વિહગસ્ય સ્વરઃ પરુષઃ. કાકસ્ય સ્વરઃ પરુષઃ. ત્યારબાદ ત્રીજો ગદ્યખંડ, મહર્ષિઃ આપદધૌમ્યઃ શ્રુતેન તપસા ઔદાર્યેણ ચાતિ વિશ્રુતઃ. ઉપરિષ્ટાत् કઠોરોપ્યસૌ શિષ્યેષુ ભૃશમ અસ્નિહ્યત. તસ્ય શિષ્યેષુ ઉપમન્યુનામા એકતમઃ શિષ્ય આસીत्. ગુરુણા ગોચરણાય નિયુક્તો સૌ ધેનુભિઃ સહ વને દિनं નયતિ સાયં ચાશ્રમં પ્રતિ નિવર્તતે. એકદા ગુરુસ્તમ પૃચ્છત, વત્સ અદ્યત્વે કિં ભુંક્ષે. પીવાનસि ત્વં. સોવદત, અહં ભિક્ષાન્નેન સ્વોદરં પૂરયામિ. ગુરુણા કથિતમ, વત્સ બ્રહ્મચારિણા છાત્રેણ ગુરવે
अनिवेद्य किमपि न भक्षणीयम्। भिक्षान्नाद् गुर्यद् ददाति तदेव स गृह्णीयात्। ત્રીજા ગદ્યખંડના પ્રશ્નોને જોઈએ અને એના ઉત્તરને જોઈએ। પ્રશ્ન પહેલો, ઉપમન્યોઃ ગુરુ કઃ આસીત? તો કે મહર્ષિ આપદોદ્ધૌમ્યઃ उपमन्योः गुरु आसीत्। उपमन्योः गुरुः कस्मिन् विषये विश्रुतः आसीत्? उपमन्योः गुरुः तस्य श्रुतेन तपसा औदार्येण च विश्रुतः आसीत्। महर्षि आपोद्धौम्यः स्वभावेन उपरिष्टात् कठोरः अपि शिष्येषु भृशम् अस्निह्यत्। ત્રીજા પ્રશ્નનો જવાબ, उपमन्युः केन स्वोदरं पूरयति स्म? उपमन्युः भिक्षान्नेन स्वोदरं पूरयति स्म। चौथो गद्यखंड, धारादेशे भोजः नाम नृपतिः स सर्वदा सर्वथा प्रजाः रक्षति। कदाचित् कस्यचित् कुम्भकारस्य भार्या राजगृहं गच्छति, द्वारपालं वदति च, हे द्वारपाल, अहं भूपस्य समीपं गमनाय तस्य च दर्शनायत्र आगच्छम् इति। द्वारपालः पृच्छति, किं प्रयोजनं नृपस्य दर्शनेन इति। सा अकथयत्, तत् अहं नृपस्य अग्रे एव भाषे इति। चौथा गद्यखंडनो पहलो प्रश्न, धारानगरे किं नाम नृपतिः? धारानगरे भोजः नाम नृपतिः अस्ति। नृपः सर्वदा किं करोति? नृपः सर्वदा सर्वथा प्रजाः रक्षति। कदाचित् राजगृहं का गच्छति, कं वदति च। कदाचित् कस्यचित् कुम्भकारस्य भार्या राजगृहं गच्छति, द्वारपालं वदति च। सा द्वारपालं किं वदति? सा द्वारपालं वदति, हे द्वारपाल, अहं भूपस्य समीपं गमनाय तस्य च दर्शनाय अत्र आगच्छम्। पांचमो गद्यखंड, स्वापल्ली नामेकः ग्रामः आसीत्, तत्र बहवः कुक्कुराः वसन्ति स्म। तेषां तीक्ष्णदन्तः नाम वृद्धः सारमेयः अग्रेसरः। एकदा गङ्गास्नानाय तस्येच्छा सञ्जाता। ततः सारमेयाणां सभायां सः अघोषयत्, हे शुनकाः, भागीरथ्याः दर्शनं पवित्रं, भागीरथ्यां कृतं स्नानं पापहरं, तस्मात् गङ्गास्नानेन पुण्यप्राप्तये काशीमहं गच्छामि। मया एष निश्चयः कृतः। हे पुत्र असूयक, त्वमत्रैव तिष्ठ, जनन्याः सेवां कुरु। पांचमा गद्यखंडना प्रश्नमानो पहलो प्रश्न, स्वापल्ली ग्रामे के वसन्ति स्म? स्वापल्ली ग्रामे बहवः कुक्कुराः वसन्ति स्म। कुक्कुराणाम् अग्रेसरः कः आसीत्? तीक्ष्णदन्तः नाम वृद्धः सारमेयः कुक्कुराणाम् अग्रेसरः आसीत्। भागीरथ्यां कृतं स्नानं कीदृशं? भागीरथ्यां कृतं स्नानं पापहरम्। तीक्ष्णदन्तः असूयकं किम् अवदत्? तीक्ष्णदन्तः असूयकम् अवदत्, हे पुत्र असूयक, त्वमत्रैव तिष्ठ, जनन्याः सेवां कुरु च। छठो गद्यखंड, डॉक्टर विक्रम साराभाई महोदयः महान् वैज्ञानिकः आसीत्। स विश्वशान्त्यै विज्ञानस्य पुरस्कर्ता आसीत्। स्वजन्मप्रदेशे गुर्जरराज्ये अहमदाबाद महानगरे भौतिकविज्ञानस्य ज्ञानप्रसारार्थम् एका प्रयोगशाला स्थापिता। भौतिकी अनुसन्धानप्रयोगशाला विश्वप्रसिद्धा वर्तते। इयं संस्था PRL इति संक्षिप्तनाम्ना विख्याता। अत्र खगोलविज्ञान, अवकाशविज्ञान, भौतिकविज्ञान इत्यादीनाम् अध्ययनं भवति। छठा गद्यखंडना प्रश्नो જોઈએ। डॉक्टर विक्रम साराभाई कः आसीत्? डॉक्टर विक्रम साराभाई महान् वैज्ञानिक आसीत्। डॉक्टर विक्रम साराभाई कस्य पुरस्कर्ता आसीत्?
डॉक्टर विक्रम साराभाई विश्वशान्त्यै ज्ञानस्य विज्ञानस्य पुरस्कर्ता आसीत्। गुर्जरराज्यस्य डॉक्टर विक्रमस्य जन्मप्रदेशः कः? तो के गुर्जरराज्यस्य अहमदाबाद महानगरं डॉक्टर विक्रमस्य जन्मप्रदेशः आसीत्। भौतिकी अनुसंधान प्रयोगशालायाः संक्षिप्तं नाम किम्? भौतिकी अनुसंधान प्रयोगशालायाः संक्षिप्तनाम PRL इति। गद्यखंड 7मो। स्वयंभुवः मनोः वंशे अंगनामकः राजा अभवत्। स दयालु धर्मनिरतरः च आसीत्। तस्य वेन नामकः पुत्रः सम्भवत्। सः क्रूरः अधर्मनिरतः च आसीत्। तेन यज्ञ दानादीनि सत्कर्माणि निषिद्धानि। दुर्जनाः सत्कारिताः सज्जनाः च दुष्कारिताः। पहलो प्रश्न, स्वयंभुवः नाम मनोः वंशे कः राजा अभवत्? स्वयंभुवः मनोवंशे अंगनामकः राजा अभवत्। वेनः कीदृशः आसीत्? वेनः क्रूरः अधर्मनिरतः च आसीत्। वेनेन कानि कर्माणि निषिद्धानि? वेनेन यज्ञदानादीनि सत्कर्माणि निषिद्धानि। वेनेन के सत्कारिताः के दुष्कारिताः च? वेनेन दुर्जनाः सत्कारिताः सज्जनाः दुष्कारिताः च। गद्यखंड 8मो। एकदा कयाचित् देवांगनया दुर्वाससे मुनये कश्चित् दिव्यः रत्नहारः प्रदत्तः। सोऽपि तपोनिधिस्तं दिव्यहारं सुरपतये अयच्छत्। अथ देवेन्द्रः स्वस्य ऐरावतस्य मस्तके तं रत्नहारं कौतुकेन न्यदधात्। तदा स गजस्तं दूरे प्राक्षिपत्। ततः अतिरोषणः दुर्वासा निज उपहारस्य हारस्य च एवं अवमानं वीक्ष्य देवेन्द्रं तथैव सर्वान् शूरान् अतः परं यूयं सर्वे बलहीनाः भूत्वा असुरैः पराजिता भविष्यथ इति अशपत्। ततः देवेन्द्रेण सहिताः सर्वे देवा युद्धैः असुरैः पराभूताः संजाताः। प्रश्न से एकदा देवांगनया दुर्वाससे कः प्रदत्तः? तो उत्तर में एकदा देवांगनया दुर्वाससे मुनये दिव्यः रत्नहारः प्रदत्तः। देवांगना दिव्यहारं कस्मै अयच्छत्? देवांगना तं दिव्यहारं शूरपतये अयच्छत्। देवेन्द्रः रत्नहारं कुत्र न्यदधात्? देवेन्द्रः कौतुकेन स्वस्य ऐरावतस्य मस्तके तं रत्नहारं न्यदधात्। दुर्वासाः किम् अशपत्? दुर्वासाः देवेन्द्रं तथैव सर्वान् शूरान् अतः परं यूयं सर्वे बलहीनाः भूत्वा असुरैः पराजिता भविष्यथ इति अशपत्।